श्रूयते वा? महोदय, निक् श्रूयते। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां संजीवयत्यखिल शक्तिधर स्वधाम्ना श्रवणत्वगादीन् प्राणान् तप्यमाने तदा देवे सेन्द्राः साग्निपुरोगमाः। पारायणं कुर्मः सर्वेपि मिलित्वा पठामः, मन्दमेव पठामः। तप्यमाने तदा देवे सेन्द्राः साग्निपुरोगमाः सेनापतिमभीप्सन्तः पितामहम् उपागमन्। यदा देवः शिवः तपश्चर्यां भार्यया सह उमादेव्या सह करोति तदा अग्निप्रभृतयः देवाः सर्वेपि एकः देवसेनापति। ते न जानन्ति तत्र जातः सेनापतिरिति न जानन्ति, तावत्पर्यन्तमेव जानन्ति अग्नि तत्तेजः गृहीतः। तदनन्तरे पार्वत्याः कोपः जातः, शापं दत्तवती एवं कष्टं प्राप्तवन्तः देवाः। शिवः अपि तपश्चर्यां कर्तुं गतवान् उमादेव्या सह। ततो ब्रुवन् सुराः सर्वे भगवन्तं पितामहं प्रणिपत्य राम सेन्द्राः साग्निपुरोगमाः। तदनन्तरं ते सर्वेपि सुराः सेन्द्राः सुराः इन्द्रसहिताः सुराः अग्निपुरोगमाः अग्निना सहिताः एते सर्वेपि धनम् अवदन् अब्रुवन्। येन सेनापतिर्देव दत्तो भगवता पुरा स तपः परमास्थाय तप्यते स्म स होमया। येन सेनापतिः देवदत्तः, हे देव हे ब्रह्मन्, येन अस्माकं सेनापतिः मनसा दत्तः संकल्पेन दत्तः भगवता पुरा मनसा नाम अहं सेनापतिं ददामि भवतां नायकं ददामि इति संकल्पं कृत्वा पार्वत्या सह संगतः। किन्तु स तपः परमास्थाय तप्यते स्म स होमया। सः इदानीम् अस्माकमेव प्रार्थनया सन्तानं न प्राप्य, देवाः उक्तवन्तः पूर्वं भवान् सन्तानं न प्राप्नोति, अतः सः इदानीं तपः परम् आस्थितः, तपः करोति। यदत्रानन्तरं कार्यं लोकानां हितकाम्यया संविधत्स्व विधानज्ञ त्वं हिनः परमागतिः। अतः इदानीम् अनन्तरं किं कर्तव्यं? प्राप्तः पुत्रः अस्माभिः प्रतिबद्धः, आगतं तेजः तत् किमभवत् इति वयं न जानीमः। अतः अनन्तरं किं कर्तव्यमिति विधानं त्वमेव जानासि। हे भगवान् ब्रह्मणा गतिः त्वमेव अस्माकं गतिः, अस्माकं दिक् त्वमेव।
अन्याः दिशः न सन्ति त्वमेव दिक् देवतानां वचः श्रुत्वा सर्वलोकपितामहः मा सान्त्वयन् मधुरैर्वाक्यैः त्रिदशान् इदमब्रवीत् देवतानां वचः सर्वं श्रुत्वा सर्वलोकपितामहः सः ब्रह्मा मधुरैर्वाक्यैः चिन्तां न कुर्वन्तु इति मधुरभाषणं कृत्वा त्रिदशान् इदम् अब्रवीत् देवान् सर्वान् एवम् उक्तवान् शैलपुत्र्या यदुक्तं तत् न प्रजाः स्वासु पत्नीषु तस्याः वचनमक्लिष्टं सत्यमेव न संशयः शैलपुत्री पूर्वम् उक्तवती वयं शैलपुत्रीं शैलजां सन्तानं न प्राप्नुहि इति वयम् उक्तवन्तः अतः शैलपुत्र्याः अपि इदानीं सन्तानः नास्ति भवतां गर्भे अपि भवतां पत्नीनां गर्भे अपि सन्तानः न भविष्यति अतः स्वासु पत्नीषु प्रजा न भविष्यति तस्याः वचनम् अक्लिष्टं सत्यमेव न संशयः शैलपुत्र्या शैलजया यदुक्तं वचनं तत् सत्यमेव भविष्यति अन्यथा न भविष्यति अतः किं करणीयमिति भवन्तः एव चिन्तयन्तु चिन्तयामः चिन्तां न कुर्वन्तु चिन्तयामः इयमाकाशगंगा च मुक्ताचनः जनयिष्यति देवानां सेनापतिमरिन्दमम् अतः इदानीं किं कर्तव्यम् इत्युक्ते वयं गंगायां भूमौ तत् स्थापितवन्तः अग्निः रक्षणमकरोत् शिवस्य तेजसः पुनः अग्निः तत् गंगायां त्यक्तवान् इदानीं त्यक्तवान् इति भवन्तः न जानन्ति अतः अग्नेः समीपे अस्ति खलु तेजः तत् तेजः भवन्तः आकाशगंगायां स्थापयन्तु इयम् आकाशगंगा च यस्यां पुत्रं हुताशनः जनयिष्यति देवानां सेनापतिमरिन्दमम् अतः अग्नेः समीपे यत् तेजः वर्तते शरवणे तत् शैलरूपेण जातं तत् तेजः शिवस्य तेजः तत् आकाशगंगायां त्यज्यताम् सा आकाशगंगा एव इदानीं भवतां सर्वेषां नायकं ददाति ज्येष्ठा शैलेन्द्रदुहिता मानयिष्यति तं सुतं जनयिष्यति ज्येष्ठा शैलेन्द्रदुहिता मानयिष्यति तं सुतं हिमवतः ज्येष्ठपुत्री अस्ति खलु गंगा सा गंगा स्वभगिन्याः कृते उमायाः कृते संकल्पितः पुत्रः मया धार्यते इति मया कुमाररूपेण स्वीक्रियते इति ज्येष्ठा गंगा अंगीकारं ददाति अतः भयं किमपि नास्ति जनयिष्यति देवानां सेनापतिमरिन्दमं ज्येष्ठा शैलेन्द्रदुहिता मानयिष्यति तं सुतम् उमायाः तद्बहुमतं भविष्यति न संशयः उमादेवी अपि पार्वती अपि तत् अंगीकरोति मम भगिनी एव खलु मम गर्भं मम भगिनी धारयति अतः गंगां
न शपति। उमादेवी गंगां न शपति। तच्छ्रुत्वा वचनं तस्य कृतार्थाः रघुनंदन प्रणिपत्य सुराः सर्वे पितामहम् अपूजयन्। तद्वचनं श्रुत्वा सर्वेपि देवाः सन्तुष्टाः अभवन्। ओ इदानीम् अस्माकं सेनापतिः लभ्यते, गंगा द्वारा लभ्यते। प्रणिपत्य सुराः सर्वे पितामहम् अपूजयन् ते गत्वा परमं राम कैलासं धातुमण्डितम् अग्निं नियोजयामासुः पुत्रार्थं सर्वदेवताः। शैलरूपेण पर्वतरूपेण शिवस्य तेजः अस्ति। तद् अग्निः कथञ्चित् रक्षन् शरवणे तत्र स्थापयन् अस्ति। अतः तस्य समीपं गत्वा ते गत्वा परमं राम कैलासं धातुमण्डितं, कैलासपर्वत समीपं गतवन्तः। धातुमण्डितम् अनेकैः धातुभिः अनेक वर्णशिलाभिः वर्णपाषाणैः सुन्दरं वर्तते कैलास स्थानं। कैलासपर्वतस्थानम् अतीव सुन्दरमस्ति। अतः तत्र सुन्दरे स्थाने ते सर्वेपि गत्वा अग्निं नियोजयामासुः पुत्रार्थं सर्वदेवताः। अग्निं प्रार्थितवन्तः, हे अग्ने त्वं देवसेनापतिं पुत्रं गंगा द्वारा प्राप्नुहि इति। देवकानिदं ते देव समाधत्स्व हुताशन शैलपुत्र्यां महातेजः गंगायां तेज उत्सृज। एतत् सर्वं देवकार्यं। हे अग्ने त्वं किञ्चित् धैर्यं करोतु, भयं न करोतु। तव समीपे यत् तेजः अस्ति, रुद्रतेजः अस्ति वा नास्ति वा? तत् तेजः यदस्ति तत् गंगायाम् उत्सृज, गंगायां यज, गंगा मध्ये प्रवेशय तत् तेजः। एतत् देवकार्यम् अवश्यं कर्तव्यम्। समाधत्स्व, सम्यक् आधानं कुरु, मनसि निस्संकोचं शृणोतु भवान्। हुताशन, हे अग्ने हुतम् अश्नाति इति हुताशन। वयं स्वाहा स्वाहा इति यद् दद्मः तत्सर्वं खादति कः? अग्निः। अतः अग्निः हुताशनः, तत्सर्वं खादति। वयं स्वाहा स्वाहा इति दद्मः तर्हि तत् स्वीकरोति, अश्नाति, अतः हुताशनः। शैलपुत्र्यां महातेजः, शैलपुत्र्यां गंगायां तव समीपे यत् तेजः अस्ति तत् तेजः उत्सृज। देवतानां प्रतिज्ञाय गंगामभ्येत्य पावकः गर्भं धारय वै देवी देवतानाम् इदं प्रियम्। अनन्तरं देवतानां वचनं श्रुत्वा अग्निः अपि गंगा समीपं गतवान्। हे देवी अम्बा भगवती गंगे, एतद् देवकार्यम्। अहं पूर्वं रक्षितवान् यत् तेजः, शिवस्य तेजः, तत् तेजः भवत्याम् अहं स्थापयामि। गर्भं धारय, अहं यत् तेजः ददामि तत् तेजः धारयित्वा गर्भवती भव। देवतानाम् इदं प्रियम्। एवं कार्यं करोति तर्हि देवतानाम् इष्टं भवति। ज्ञातम्? अतः एवं कुरु इति उक्तवान्। इत्येतद्वचनं श्रुत्वा दिव्यं रूपम् अधारयत्। वचनं हुताशनस्य अग्नेः वचनं श्रुत्वा गंगा नदी अस्तु इति
दिव्य रूपं धारितवती, सुंदर रूपं धारितवती। यथा सुंदरम तथा सुंदरम रूपं धारितवती का गंगा। दिव्यं रूपमधारयत् स तस्यां महिमां दृष्ट्वा समन्तादवशीर्यता समन्ततस्तदा देवीम् अभ्यषिञ्चत पावकः। तस्याः महिमां महत्वं, गंगा महासौन्दर्य राशिः अभवत्। तद्दृष्ट्वा दिव्यं दृष्ट्वा समन्ताद् अवशीर्यता। अग्निः सम्यक् एकत्र धारयितुं न शक्तः। अग्निः अपि तत्तेजः खण्डखण्डशः एव नद्यां दत्तवान्। कस्यां नद्यां? गंगानद्यां। गंगानद्यां खण्डखण्डशः समन्ततस्तदा देवीम् अभ्यषिञ्चत पावकः। सर्वत्र स्वेन धृतं तेजः सर्वं स्थापितवान्। सर्वस्रोतांसि पूर्णानि गंगायाः रघुनंदन। सर्वप्रवाहाः सर्वेपि शिवस्य तेजसा, अग्निना दत्तेन शिवस्य तेजसा पूर्णानि अभवन्। तमुवाच ततो गंगा सर्वदेव पुरोगमम् अग्निम् उक्तवती। भवान् एवं कृतवान्, अहं धारयितुं न शक्नोमि। अशक्ता धारणे देव तेजस्तव समुद्धतं। भवान् यत् तेजः धारितवान् तेजः खण्डखण्डशः एव पतितं, तथापि अहं धारयितुं न शक्नोमि। मम शक्तिर्नास्ति, अहम् अशक्ता अस्मि। दह्यमाना अग्निना तेन संप्रव्यथित चेतना। तत्र महत् तेजः वर्तते, महा उष्णता वर्तते। भवदुष्णत्वं न सहे, शिवस्य वीर्य उष्णत्वमपि अहं न सहे। उभयथा अहं शक्तिहीना अस्मि। अथा ब्रवीदिदं गंगां सर्वदेव हुताशनः इह हैमवते पार्श्वे गर्भोऽयं सन्निवेश्यताम्। हे देवी, सर्वतः एवं न शक्ता चेत्, सर्वथा त्वं न शक्ता चेत्, एतत् तेजः सर्वमपि कथञ्चित् हिमालयस्य समीपे भूमौ शरवणमस्ति। शरवणं रेल्लु, शरा इत्युक्ते रेल्लु इति वदन्ति। नदी मध्ये भवति खलु रेल्लु, तत् शरवणं। तत्र हिमवतः पार्श्वे तत् तेज इति उक्तवान्। सन्निवेश्यतां श्रुत्वा तु अग्निवचो गंगा तं गर्भम् अतिभास्वरम् उत्ससर्ज महातेजाः स्रोतोभ्यो हि तदा नघा। सर्वप्रवाहेभ्यः बलात् आनीय तत्तेजः हिमवतः पार्श्वे विद्यमान शरवणस्थाने दत्तवती। यदस्य निर्गतं तस्मात् तप्तजाम्बूनद प्रभं कांचनं धरणीं प्राप्तं हिरण्यम् अतुल प्रभं ताम्रं कार्ष्णायसं चैव तैक्ष्ण्यादेव अभिजायत। तत्र यत्तत् तेजः सर्वत्र लघु लघु रूपेण यत् पतितं तेजः तत्सर्वं कुत्रचित् सुवर्ण रूपेण सम्यक् कान्तियुक्तं
जाम्बूनदं बंगारं कुत्रचित् हितं रमणीयं च हिरण्यरूपेण सम्यक् कान्तियुक्तम् एकत्र हितकरं सुन्दरम् एकत्र तत् हिरण्यमभवत् सुवर्णमभवत् एवं ताम्रमभवत् कार्ष्णायसमभवत् भिन्न भिन्नं यदा गंगा नदी शुद्धं कृत्वा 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 तत्तेजः एकत्र स्थापितवती मलिनं सर्वं गतं मलिनं सर्वमेव सुवर्णं तत्तेजसः मलिनमेव सुवर्णं तत्तेजसः मलिनमेव रजतं तत्तेजसः मलिनमेव ताम्रं तत्तेजसः मलिनमेव सर्वद्रव्यम् अभवत् ताम्रं कार्ष्णायसं चैव तैक्ष्ण्यादेव अभिजायत इत्युक्ते अभ्यजायत इति अस्माभिः चिन्तनं करणीयम् मलं तस्याभवत् त्रपु तत्र त्रपु सीसकमेव च इतोपि मालिन्यम् इतोपि बहु मालिन्यं यदस्ति तद् अत्यन्तं मलिनं तत् त्रपु अभवत् सीसम् अभवत् नगरं सीसम् अपि अभवत् सत्तु सत्तु अपि अभवत् तदेतद्धरणीं प्राप्य नानाधातुरवर्धत तदेव एतद्धरणीं प्राप्य अनेक धातुरूपं प्राप्नोत् विविध पाषाणरूपमपि प्राप्नोत् निक्षिप्तमात्रे गर्भ्यं तदेतद्धरणीं प्राप्य नानाधातुरवर्धत निक्षिप्तमात्रं गर्भं गर्भे तु निक्षिप्तमात्रे गर्भे तु तेजोभिरभिरञ्जितं सर्वं पर्वतसन्नद्धं सौवर्णमभवद्वनं यदा एतत् सुवर्णं सर्वत्रापि पतितं तद्वनम् अपि अरण्यमपि सुवर्णमयम् अभवत् पर्वताः अपि सुवर्णमयाः अभवन् सर्वं पर्वतसन्नद्धं सौवर्णम् अभवत् वनं पर्वतेन सह सम्बद्धं यत् वनमस्ति तद्वनं सर्वं सुवर्णम् अभवत् जातरूपमिति ख्यातं तदा प्रभृति राघव अतः सुन्दरं रूपं जातमिति कृत्वा वनं सर्वं सुन्दरम् अभवत् सुवर्णपातेन इति कृत्वा सुवर्णस्य नामान्तरमुक्तं जातरूपम् सुवर्णस्य अन्यत् नाम किं जातरूपम् जातरूपम् उत्तमम् सुवर्णं पुरुषव्याघ्र हुताशन समप्रभं तृणवृक्षलतागुल्मं सर्वं भवति काञ्चनं तत्र एतत् सुवर्णस्य पातेन सर्वत्र अग्निकान्तिरेव अस्ति वनस्यापि अग्निकान्तिः तृणस्यापि अग्निकान्तिः वृक्षस्यापि अग्निकान्तिः गुल्मस्यापि अग्निकान्तिरेव सर्वं काञ्चनम् अभवत् तं कुमारं ततो जातं सेन्द्राः सह मरुद्गणाः क्षीरसंभावनार्थाय कृत्तिकाः समयोजयन् यत् प्रधानं भागं तत्र स्थापितवती देवी शरवणे तत्र एकः पुत्रः जातः तस्य क्षीरं कथम् इति सन्देहः आगतः पुत्रः जातः पुत्रस्य क्षीरं कथं स्तन्यं कः ददाति तदानीं सेन्द्राः मरुद्गणाः क्षीरसंभावनार्थाय कृत्तिकाः समयोजयन् कृत्तिका नक्षत्र देवताः प्रार्थितवन्तः
कृत्तिका इति एक नक्षत्र तत् षड् नक्षत्र स्वरूपं भवति षड् नक्षत्राणि मिलित्वा कृत्तिका इति नाम दूरतः तानि भिन्न भिन्न रूपेण न दृश्यन्ते एकरूपेण इव दृश्यन्ते इति अस्मदीयाः पूर्वजाः ज्ञातवन्तः अतः तां कृत्तिकाः षट् ताः कृत्तिकाः प्रार्थितवन्तः देवा क्षीरं ददातु पुत्रः अस्ति एषः बालकः अस्ति पुत्रः उत्पन्नः गङ्गायाः क्षीरं नास्ति अतः कृपया क्षीरं ददातु वत्से कृपया क्षीरं ददातु अन्यावत्स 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 षड् वत्साः क्षीरं दत्तवत्यः ताः क्षीरं जातमात्रस्य कृत्वा स्वयं समयम् उत्तमं ददुः पुत्रोऽयमस्माकं सर्वासामिति निश्चिताः ते उक्तवन्तः एषः अस्माकं सर्वेषां पुत्रः भवति अस्माकं सर्वासां पुत्रः भवति चेत् वयं क्षीरं दद्मः तर्हि देवाः अङ्गीकृतवन्तः अस्तु भवत्याः एव पुत्रः भवती क्षीरं ददाति अतः भवत्याः पुत्रः भवती क्षीरं ददाति अतः भवत्याः पुत्रः भवती ददाति भवती ददाति भवती ददाति भवती ददाति षड् जनाः भवत्याः क्षीरं ददति अतः षण्णामपि भवतीनां पुत्रः एषः ततस्तु देवताः सर्वाः कार्तिकेय इति ब्रुवन् ओ अस्तु इतः प्रभृति एषः जातः पुत्रः कार्तिकेयः जयतु कार्तिकेयः जयतु स्कन्दः एवं कार्तिकेयम् इति ब्रुवन् पुत्रस्त्रैलोक्य विख्यातः भविष्यति न संशयः तेषां तद्वचनं श्रुत्वा स्कन्नं गर्भपरिस्रवे स्नापयन् परया लक्ष्म्या दीप्यमानं यथानलम् गर्भपरिस्रवे स्कन्नं गर्भस्थाने हिमालय पर्वतस्य गर्भस्थाने एक शरवणस्थाने जातः एषः स्कन्नः जार्याडु चेरुकुनाडु जार्याडु इति कृत्वा स्नापयन् स्नानं कारितवन्तः परया लक्ष्म्या दीप्यमानं यथानलं यथा अग्निः सम्यक् प्रकाशते तथा सः बालकः अपि सम्यक् प्रकाशते स्कन्द इत्यब्रुवन् देवाः स्कन्नं गर्भपरिस्रवे हिमालयस्य गर्भपरिस्रवे स्कन्नः जातः जार्चबड्डाडु अतः एषः स्कन्दः जयतु स्कन्दः जयतु स्कन्दः जयतु स्कन्दः जयतु स्कन्दः जयतु स्कन्दः इति सर्वेपि स्कन्द इति अब्रुवन् कार्तिकेयं महाबाहुं काकुत्स्थ ज्वलनोपमं प्रादुर्भूतं ततः क्षीरं कृत्तिकानाम् अनुत्तमं षण्णां षडाननो भूत्वा जग्राहस्तनजं पयः तदनन्तरं मुखमागतम् एकमुखं नास्ति षट् कन्यकाः षट् कृत्तिकाः क्षीरं दातुं सिद्धाः सन्ति अतः षण्णां स्तनेभ्यः क्षीरं पातुं षट् मुखः अभवत् षण्मुखः अभवत् षडाननः अभवत् जयतु षडाननः जयतु षडाननः जयतु षडाननः जयतु षडाननः जयतु षडाननः गृहीत्वा क्षीरमेकाह्ना सुकुमार वपुस्तदा अजयत्स्वेन वीर्येण दैत्य सैन्य गणान् विभुः एकाह्ना एव एकदिने एव क्षीरं पीतवान् प्रतिदिनं पञ्चवर्षपर्यन्तं त्रिवर्षपर्यन्तं न पीतवान् केवलम् एकदिनमेव पीतवान् सुकुमार वपुस्तदा
अजयत्स्वेन वीर्येण दैत्य सैन्यगणान् विभुः महापराक्रमशाली भूत्वा दैत्य सैन्यगणान् सर्वान् अपि जितवान् तारकासुरं हतवान् सुरसेना गणपतिः अभ्यषिञ्चन् महाद्युतिं ततस्तमराः सर्वे समेत्याग्निपुरोगमाः सर्वेपि अग्निपुरोगमाः अग्निप्रभृतयः देवाः सर्वे आगतवन्तः आगत्य सुरसेना गणपतिमभ्यषिञ्चन् महाद्युतिम् एषः सुरसेना गणपतिः सुरसैन्यानां गणस्य अधिपतिः प्रमथगणानाम् अधिपतिः देवतानाम् अधिपतिः इति उक्तवन्तः अत एव कुमारस्वामी गणपतिः भिन्नः न इत्यपि एका कथा अस्ति कुमार एव गणपतिः गणपतिरेव कुमारः इत्यपि अस्ति एका कथा एष ते राम गंगायाः विस्तरोऽभिहितो मया कुमार संभवश्चैव धन्यः पुण्यस्तथैव च हे राम शृणोति वा कुमार संभव विषयम् अहम् उक्तवान् गंगायाः विस्तरम् अहम् उक्तवान् एषा कथा अतीव पुण्या श्रुतवती वा तर्हि पुण्यं प्राप्तं श्रुतवान् वा तर्हि पुण्यं प्राप्तं भवता भक्त्या भक्तश्चयः कार्तिकेये काकुत्स्थः भुवि मानवा आयुष्मान् पुत्र पौत्रैश्च स्कंद सालोक्यतां व्रजेत् यः एतां कथां शृणोति कार्तिकेयोत्पत्तिं स्कंदोत्पत्तिं षण्मुख उत्पत्तिं यः शृणोति तस्य सः कार्तिकेये भक्त्यः भवति एवं सर्वैरपि स्तूयते आयुष्मान् भवति पुत्रवान् भवति पौत्रवान् भवति अन्ते स्कंदलोकं गच्छति कुमारस्वामी लोकं गच्छति ओम तत्सदित्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 37 सर्गः तां कथां कौशिको रामे निवेद्य मधुराक्षरां पुनरेव अपरं वाक्यं काकुत्स्थमिदमब्रवीत् तदनन्तरम् एतां कथां सर्वामपि निवेद्य उक्त्वा पुनः विश्वामित्रः श्रीरामचन्द्रं प्रति पुनः उक्तवान् हे राम शृणोतु अयोध्याधिपतिर्वीर पूर्वमासीन्नराधिपः सगरो नाम धर्मात्मा प्रजाकामः स च अप्रजः हे वत्स राम शृणोति वा भवान् शृणोति वा राम आम् महोदय सम्यक् शृणोमि महोदय सम्यक् शृणोमि तर्हि हे राम शृणोतु अन्य विषयमपि अहं वदामि स्वर्गलोकं गता कुमारम् उत्पादितवती गंगा इति अहम् उक्तवान् श्रुतवान् इदानीम् अन्य विषयमपि वदामि शृणोतु पूर्वकाले भवतामेव पूर्वजः अयोध्यायाः अधिपतिः अस्ति अयोध्यायाः अधिपतिः सः महाराजः तस्य नाम सगरः इति सगरो नाम धर्मात्मा सः धर्मशीलः प्रजाकामः उत्तम संतानार्थी वर्तते स च अप्रजः तस्य संतानः न जातः वैदर्भदुहिता राम केशिनी नाम नामतः ज्येष्ठा सगरपत्नी सा धर्मिष्ठा सत्यवादिनी तस्य सगर महाराजस्य पत्नी द्वयम् एका पत्नी वैदर्भदुहिता विदर्भ महाराजस्य पुत्री एका
सगरमहाराजस्य पत्नी तस्याः नाम केशिनी केशाः सन्ति खलु अतः केशिनी सा केशिनी नामतः केशिनी ज्येष्ठा एषा ज्येष्ठा पत्नी सगर पत्नी सा धर्मिष्ठा सत्यवादिनी धर्मवती सत्यमेव वदति असत्यं न वदति बुद्धिमती अरिष्टनेमेर्दुहिता सुपर्ण भगिनी तु सा द्वितीया सगरस्यासीत् पत्नी सुमति संज्ञिता द्वितीया पत्नी सुमतिः एषा अरिष्टनेमेः पुत्री एतस्याः पिता अरिष्टनेमिः सुपर्णस्य भगिनी सुपर्णः नाम गरुडः गरुडस्य सोदरी एतस्याः सोदरः गरुडः सुपर्ण भगिनी तु सा द्वितीया सगरस्यासीत् पत्नी ज्येष्ठ पत्नी केशिनी द्वितीय पत्नी सुमति सुमति संज्ञिता ताभ्यां सह महाराजः पत्नीभ्यां तप्तवांस्तपः हिमवन्तं समासाद्य भृगु प्रस्रवणे गिरौ ताभ्यां पत्नीभ्यां केशिन्या सह सुमत्या सह सह हिमालय पर्वत समीपं गतवान् तत्र भृगु प्रस्रवणम् इत्यस्ति भृगु महर्षिः अपि तत्र निवासं करोति तत्र जलपातः अपि अस्ति भृगु महर्षिः यत्र वर्तते तत्रैव जलपातः अस्ति इति तस्य स्थानस्य नाम भृगु प्रस्रवणम् तस्य पर्वतस्यापि नाम भृगु प्रस्रवणम् इति भृगु प्रस्रवणे गिरौ अथ वर्षशते पूर्णे तपसाराधितो मुनिः सगराय वरं प्रादात् भृगुः सत्यवतां वरः शतवर्षाणि अभवन् ज्येष्ठा केशिनी अपि तपः करोति कनिष्ठा सुमतिः अपि तपः करोति तयोः सन्तानार्थं सगरः महाराजः अपि तपः करोति तदा तस्य अतीव तपसा तेन सन्तुष्टः सत्यवतां वरः भृगुः सगराय वरं दत्तवान् हे सगर पत्नीभ्यां सहितः त्वं सम्यक् तपः करोति तव वरं ददामि इत्युक्तवान् अपत्यलाभः सुमहान् भविष्यति तवानघ महान् सन्तानलाभः भविष्यति कीर्तिं च अप्रतिमां लोके प्राप्स्यसे पुरुषर्षभ हे पुरुषश्रेष्ठ त्वम् असमानां कीर्तिमपि प्राप्स्यसे एका जनयिता ताता पुत्रं वंशकरं तव षष्ठीं पुत्रसहस्राणि अपरा जनयिष्यति द्वे पत्न्यौ स्तः खलु एका वंशकरं पुत्रं जनयति एका 60,000 पुत्रान् जनयति 60,000 पुत्रान् जनयति एका वंशकरम् एकमेव पुत्रं जनयति भाषमाणं महात्मानं राजपुत्र्यौ प्रसाद्यतम् ऊचतुः परमप्रीते कृताञ्जलिपुटे तदा यदा मुनिः एवं वदति तदा केशिनी सुमती च द्वेपि आगत्य महोदय महोदय नमस्कारः नमस्कारः स्वामिन् स्वामिन् नमस्कारः का एकं पुत्रं जनयति का 60,000 पुत्रान् जनयति इति पृष्टवत्यौ कृताञ्जलिपुटे तदा एकः कस्याः सुतो ब्रह्मन् का बहून् जनयिष्यति एकः कस्याः सुतः एतस्याः वा एतस्याः वा एकः पुत्रः का बहून् जनयति एषा बहून् जनयति वा एषा बहून् जनयति वा
श्रोतुमिच्छामहे ब्रह्मन् सत्यमस्तु वचस्तव। हे ब्रह्मन्, भृगु महर्षे, भवतः वचनं सत्यं भवति, भवान् वदतु। किं का अहं वा एषा वा अहं वा एषा इति द्वे अपि पृष्टवत्यौ। तयोस्तद्वचनं श्रुत्वा भृगुः परमधार्मिकः उवाच परमां वाणीं स्वच्छन्दोऽत्र विधीयताम्। सः उक्तवान्, सन्तुष्टः सः भृगु महर्षिः, सः उक्तवान् स्वच्छन्दः, भवदिष्टं, भवती इच्छति वा एकपुत्रः भवति, भवती इच्छति चेत् एकपुत्रः, युवयोरेव निर्णयः, मम निर्णयः नास्ति इत्युक्तवान्। स्वच्छन्दः, भवताम् इष्टं क्रियताम्। एको वंशकरो वास्तु बहवो वा महाबलाः कीर्तिमन्तो महोत्साहः का वा कं वरमिच्छति। पुनः महर्षि पृष्टवान्, भवती किम् इच्छति, भवती किम् इच्छति, एकं वंशकरं पृच्छति वा, अनेकान् महा उत्साहवतः कीर्तिमन्तः बलवन्तः पुत्रान् इच्छति वा। वंशकरम् इच्छति वा, बलवतः पुत्रान् कीर्तिमतः पुत्रान् इच्छति वा, बलवतः अनेकान् कीर्तिकरान् पुत्रान् इच्छति वा, वंशकरम् एकम् इच्छति वा इति द्वौ अपि पुनः पृष्टवान् सः ऋषिः। मुनेस्तु वचनं श्रुत्वा केशिनी रघुनन्दन पुत्रं वंशकरं राम जग्राह नृपसन्निधौ। तदानीं भवती तिष्ठतु इति सुमतिं मुखपिधानं कारयित्वा केशिनी उक्तवती, एकः वंशकरः पुत्रः मम आवश्यकः, जग्राह नृपसन्निधौ मम अनिवार्यम् इति मत्वा पापम् अमायिका सुमतिः षष्टिपुत्रसहस्राणि सुपर्ण भगिनी, तदा सुपर्णस्य सोदरी गरुडस्य सोदरी सुमतिः षष्टिपुत्रसहस्राणि मम भवन्तु इति उक्तवती। महोत्साहान् कीर्तिमतः जग्राह सुमतिः सुतान्। सुमतिः षष्टिसहस्राणि पुत्रान् स्वीकृतवती। केशिनी वंशकरम् एकं पुत्रं स्वीकृतवती। प्रदक्षिणं ऋषिं कृत्वा शिरसाभिप्रणम्यतं जगाम स्वपुरं राजा सभार्यो रघुनन्दन। अनन्तरं भृगुमहर्षेः नमस्कारं कृत्वा प्रदक्षिणं कृत्वा नमस्कारं कृत्वा पुत्रान् गृहीत्वा गतवन्तः एते। अथ काले गते तस्य गर्भवत्यौ जातौ, तावदेव। अथ काले गते तस्य ज्येष्ठा पुत्रं व्यजायत। कालः जातः, ज्येष्ठा गर्भवती अभवत्, गर्भवत्याः तस्याः पुत्रः अपि जातः, एकः वंशकरः पुत्रः जातः। अथ काले गते तस्य ज्येष्ठा पुत्रं व्यजायत असमञ्ज इति ख्यातं केशिनी सगरात्मजम्। तस्य नाम असमञ्जः। असमञ्जः इति ज्योतिषशास्त्रानुसारेण असमञ्ज इति नाम। समञ्जनं न करोति, समन्वयं न करोति, सर्वदा आग्रहं करोति इति नामापि तथैव। आग्रहवान् असमञ्जसः इति पुत्रस्य नाम कृतवती सा ज्येष्ठा। कुमतिस्तु नरव्याघ्र गर्भतुम्बं व्यजायत। कुमत्याः एकम् आनपकाय अलाबूः उत्पन्न। एतस्य महागुड्डु अलाबूः। अलाबूः इत्युक्ते तुम्बम्। तुम्बम् इत्युक्ते तत्र सर्वेपि लघु लघु शिशवः 60,000 पुत्राः सन्ति। तत्र एकम् अलाबू इत्युक्ते एकं बुर्रा। किं बुर्रा? आनपकाय बुर्रा अभवत् एतस्य। षष्टिपुत्रसहस्राणि तुम्बभेदात् विनिसृताः। तत् एवं भेदनं कृतवन्तः। तत्र 60 लघु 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 रूपाः शिशवः उत्पन्नाः। 60 पुत्रसहस्राणि। घृतपूर्णेषु कुम्भेषु
धात्र्यास्तान् समवर्धयन् तदानीं षष्टिसहस्राणि पात्राणि आनीतवन्तः घृतपात्राणि महोदय षष्टिपुत्रसहस्राणि सागरस्य अभवंस्तदा कृतपूर्णेषु कुम्भे कालेन महता सर्वे प्राप्तवन्तः कालेन अथ दीर्घेण कालेन रूपयौवनशालिनः षष्टिपुत्रसहस्राणि सागरस्य अभवंस्तदा दीर्घेण कालेन ते सर्वेपि रूपयौवनशालिनः अभवन् षष्टिपुत्रसहस्राणि अभवन् स च ज्येष्ठो नरश्रेष्ठ सागरस्य आत्मसम्भवः बालान् गृहीत्वा तु जले सरैवाह रघुनंदन प्रक्षिप्य प्राहसन्नित्यं मज्जतस्तान् निरीक्ष्य वै एषः किं करोति स्म ज्येष्ठः एतस्याः पुत्रः सः केशिन्याः पुत्रः अयोध्यानगरे स्थितान् लघु लघु बालकान् गृहीत्वा सरयू नदीयां पातयित्वा ते लबो दिबो इति दुःखं प्राप्नुवन्ति तर्हि सम्यक् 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 इति आनन्दं प्राप्नोति स्म तादृश असमञ्जकार्यं दुष्टः भवत्याः पुत्रः एवं पापसमाचारः सज्जन प्रतिबाधकः पौराणामहिते युक्तः पित्रा निर्वासितः पुरात् पिता सगरः एषः दुष्टः अस्ति ग्रामे न भवतु इति तम् अरण्ये प्रेषितवन्तः तस्य पुत्रो अंशुमान् नाम असमञ्जस्य वीर्यवान् सम्मतः सर्वलोकस्य सर्वस्यापि प्रियं वदः तस्य विवाहः अपि अभवत् तस्य पुत्रः अंशुमान् इति जातः असमञ्जस्य पुत्रः केशिन्याः पौत्रः असमञ्जः इति असमञ्जस्य पुत्रः केशिन्याः सगरस्य च पौत्रः तस्य नाम किम् अंशुमान् एषा पितामही अभवत् सगरः पितामहः अभवत् सः सर्वलोकसम्मतः आसीत् सः अंशुमान् उत्तमः भवति इव उत्तमः ततः कालेन महता मतिः समभिजायता सगरस्य नरश्रेष्ठ यजेयमिति निश्चिता तस्य सगरस्य एकस्मिन् दिने यज्ञः कर्तव्यः अश्वमेधयागः कर्तव्यः इति बुद्धिरभवत् सकृत्वा निश्चयं राजा स्वोपाध्याय गणस्तदा यज्ञकर्मणि वेदज्ञो यष्टुं समुपचक्रमे सः वेदज्ञः यज्ञकर्मणि यष्टुं समुपचक्रमे एवं तत्सदित्यार्षे श्रीमद् रामायणे वाल्मीकि आदि काव्ये बालकाण्डे 38 सर्गः विश्वामित्रवचः श्रुत्वा कथान्ते रघुनन्दनः उवाच परमप्रीतः मुनिं दीप्तमिवानलं स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महिमहिषाः गोब्राह्मणेभ्यः शुभमस्तु लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः सस्यशालिनी येषोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शतां शतं सर्वेत्र सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाथे समभवत् तत्ते भवतु मङ्गलम् यन्मङ्गलं सुपर्णसेनता कल्पेत् पुरामृतं प्रार्थयामि तत्ते भवतु मङ्गलम् मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्तनुजाय सार्वभौमाय मङ्गलम् अमृतोत्पादने दैत्यान् घनतो वज्रधरस्य अदितिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम् श्रीन्विक्रमान् प्रक्रमतो विष्णुरमिते सहाय दास्यन् मङ्गलं राम तत्ते भवतु मङ्गलम् ऋषयः सागरात् दीपा वेदा लोकादिशते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेतत् हरिः ओम दुःखभाग् भवेत् परस्पर विरोधिन्योरेक संश्रये दुर्लभं संगतं श्री सरस्वत्योर्भूतयस्तु सदा सतां हरिः ओम।
शीघ्रं गन्तव्यम्